नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः स्तक्षद्भ्यो रथकार्येभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यश्रेभ्यो नशादेभ्यश्च वो नमो नमः श्रीभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतवन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय च यशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शिभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वित्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च श्रुताय च नमः शूराय च वबिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च शुपसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रवृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने च शुचिमते च नमः तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः स्रुत्याय च पत्राय च नमः काट्याय च नीत्याय च नमः सोध्याय च सरस्याय च नमः ॐ हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवदाय च दूरेवदाय च नमो हन्ते च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयङ्कराय च नमः शिवाय च शिवकराय च नमः तेज्याय च कोल्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः कार्याय च लाड्याय च नमः षष्ट्याय च पेद्याय च नमः त्रिहत्याय च प्रभार्याय च नमैरिण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो घोष्याय च गृह्याय च नमः स्तल्भ्याय च गृह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पाहुंसभ्याय च रजस्याय च नमः शुष्याय च हरिद्याय च नमो लोप्याय चोलप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो वधुरमाणाय च विघ्नते च नमः कृतते च प्रकृतते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विजन्मत्केभ्यो नमः निर्हतेभ्यो नमामि भक्तेभ्यः द्रापे अन्धसस्पते दरिद्रं नीललोहितम् येषां पुरुषाणां येषां पशूनां मामेर्मारोमो येषां किञ्चन ममत या ते रुद्रशिवा तनु शिवा विश्वाहवेशजी शिवा रुद्रस्य वेशजी दयानो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रवरामहे मतिम् यदा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् नरातुरम् मृडानो रुद्रातनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छं च योष्टमरराय जे पिता तदश्याम तव रुद्रप्रणीतो मानो मानो अर्धकम् क्षन्तमुतमानो क्षितम् मानो वरेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुष्मानो गोषुमानो अश्वेषुरीरिषः वीरान्